निरवध्याम् देवदेव दिव्यमहिषी अखिल जगन्मातरम् अस्मन्मातरम् अशरण्य शरण्याम् अनन्य शरणः शरणमहं प्रपद्ये वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसि जनयने सरोजहस्ते धवलधरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीदमख्यो स्फुटिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां सृजिं स्वाहां स्वरां सुधां कन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं दीप्तां वसुधां वसुधां